ॐ नीलाचलनिवास नित्याय परमात्मने बलभद्र जगन्नाथाय नमो नमः। ॐ सन्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। श्रीहरिनारायण नमो नमः। श्रीहरिनारायण नमो नमः। ॐ अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपङ्गलीला मङ्गल्यदास्तु मम मङ्गलदेवताय। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गता गतानि मालादृशोर्मधुकरीव महोत्वलेया सा मे श्रियं दिशतु सागरसम्भवाय। विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरमेद्विषोऽपि ईशा निषीदतु मयि क्षणमे क्षणार्ध मिन्देवरोदरसहोदरमिन्दिराय। आमीलिताख्यमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्वनेत्रं भूतिर्भवेन्मम भुजङ्गसयङ्गनायः। बाह्वन्तरे मधुजिताश्रितकौस्तिवेजा हारावलीव हरिनीलमयी विभाति। कामप्रजा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयाय। कालाम्बुदालिललितोरसिकैठभारे धाराधरे स्फुरति जातडिजङ्गनेव मातु समस्तजगतां महनीयमूर्ति इर्भद्राणि मे दिशतु भार्गवनन्दनाय। प्राप्तं पदं प्रथमता किल यत्प्रभावान् मङ्गल्यवाजिमधुमाथिनि मन्मथेन मज्जावमन्थरमीक्षणार्धं मन्दालसञ्चमकरालय कन्यकाय दद्यादयानुपवनो द्रविणम्बुधारा मस्मिन् किञ्चन विहङ्गशिशो विषन्ने दुष्कर्मघर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनम्बुवाह। इष्टाविशिष्टमतयोऽपि जया जयार्ध दृष्ट्या त्रिभीष्टपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टं पुष्टिं कृषिष्ट मम पुष्करभीष्टरायः। गिर्देवतेति गरुडाध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसंस्थितायि तस्यै नमस्त्रिभुवनेकगुरुस्तरुणि। श्रुतै नमस्तु शुभकर्मफलप्रसूतै रतै नमस्तु रमणीयगुणार्णवायै शक्तै नमस्तु शतपत्रनिकेतनायै पुष्टि नमस्तु पुरुषोत्तमवल्लभायै नमस्तु नालिकनिवाननायै नमस्तु दुग्धजन्मभूते नमस्तु सोमामृतसोदरायै नमस्तु नारायणवल्लभाय। सम्पत्करसकलेन्द्रियनन्दनानि सम्राजदान विभवानि सररुहकि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि सकलन्त मन्ये यत्कटाकसमुपासनाविधिः सेवकस्य सकलसम्पदः सन्तुलन। मनसिस्तं मररिहृदय सरसिज नीळे सरोजहस्ते धवळतमांसगन्धमलसेवे भवति हरिवलमनेक त्रिभुवनपतिपुरमय दिग्धस्तिमिकनकुममुखावसुजलप्रियं प्रातर्नमामि जगतं जननीमशेष लोकादिनाथगृहिणीममृतपुत्रीं कमले कमलैक्यवलभे त्वं करुणापूरतरङ्गितिरपाङ्गै अवलोकमं किञ्चनानं प्रथमपादमकृत्रिं जयया स्तुवन्ति जयसुमो विरण्णं त्रयीमयि त्रिभुवनमतरमां गुणनिधिकगुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभावितशया सुवर्णधरसङ्गरजनिर्मितं त्रिसन्नजपणितं सकोविरसुमत् इति श्रीमशङ्करविरजकनधरसुसम्पन्नम्। ॐ श्रीलक्ष्मीसिंहाभ्यां नमो नमः। उग्रं वीरं महाविष्णुर्भवतोमुखं नृसिंहं विषाणभद्रमूर्तिं मूर्तिं नमामि। सप्तमुख नृसिंहेन सप्तमुख महालक्ष्मी नमस्ते। ॐ श्रीलक्ष्मीसिंहाभ्यां नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वे पितृपुरुषः समागत्य स्वस्व पुण्यबलेन वैकुण्ठं प्रति गच्छन्तां। सर्वे सुखेन तिष्ठन्तु, कोऽपि दुःखी न भवतु। अस्य गृहस्य उत्तरोत्तरोन्नतिं भवतु। सर्वे जनाः सुखेन तिष्ठन्तु। अस्य गृहस्य ये बालाः सन्ति तेषां विद्याक्षेत्रे उत्तरोत्तरोन्नतिं भवतु, व्यवसायक्षेत्रे उन्नतिं भवतु, सर्वेषां मङ्गलं भवतु, सर्वेषां कल्याणं भवतु। श्रीहरिनारायण नमो नमः। ॐ श्रीजगन्नाथाय नमो नमः। ॐ श्रीजगन्नाथाय नमो नमः।